Namaste devotees. It is a very auspicious and divine day of Yogini Ekadashi today. So let's listen to a two-line mantra from Sri Vishnu Sahasranama today. By listening to this powerful mantra today, wealth will be obtained, diseases will be cured, negative energies will be destroyed, and happy life will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Namo Narayana. अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। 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 अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः। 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 चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः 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 चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः।